जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 29 श्लोक नंबर 1। अथ एकोनत्रिंशः सर्गः। तथागतां तां व्यथितामनिन्दितां व्यतीतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टमिवोपसेविनः। तस्याशुभं वाममरालपक्ष्मराज्यावृतं कृष्णविशालशुक्लं प्रास्पन्दतैकं नयनं सुकेश्या नीनाहतं पद्ममिवाभिताम्रम्। भुजश्च चार्वञ्चितवृत्तपीनः परार्धकाला गुरुचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनः तयोर्द्वयोः संहतयोस्तु जातः प्रस्पन्दमानः पुनरूरुरस्या रामं पुरस्तत् स्थितमाचचक्षे शुभं पुनर्हेमसमानवर्णं ईषद्रजोद्भस्तमिवातुलाक्ष्याः वासस्थितायाः शिखराग्रदन्त्याः किञ्चित् परिस्रंसतचारुगात्र्याः एतैर्निमित्तैरपरैश्च सुभ्रूः संशोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रनष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्य पुनर्बिम्बफलोपमोष्ठं स्वक्षिभ्रुकेशान्तमरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रं राहोर्मुखाच्चन्द्र इव प्रमुक्तः सावीतशोकाव्यपनीततन्द्रा शान्तज्वरा हर्षविबुद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन। इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 39 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।